संक्षेप रामायणम् श्रीमद् वाल्मीकिये रामायणे बालकाण्डम् अथ प्रथमः सर्गः। तपस्वाध्याय निरतं तपस्वी वाग्विताम्बरम् नारदं परिव्रज्य वाल्मीकिर्मुनिपुङ्गवम् गोन्वस्सिं साम्प्रतं लोके गुणवान् कस्य वीर्यवान् धर्मज्ञस्य कृतज्ञस्य सत्यवाग्यो दृढव्रतः चारित्रेण सगो युक्त सर्वभूतेषु गोहितः विद्वान् गगसमर्थश्च कश्यैकप्रियदर्शनः आत्मवान् गोजितक्रोतो द्युतिमान् कोनसूयगः कस्य बिभ्यति देवास जातरोषस्य संयुगे एतत्तच्चिम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् श्रुत्वा तैत्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्रय्य प्रकृष्टो वाक्यमब्रवीत् भगवो दुर्लभासैव ये त्वया कीर्तिता गुणा मुने वक्ष्याम्यहं भूत्वा तैर्युक्त श्रूयतां नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो तुदिमान् त्रुदिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनि बर्हनः विपुलांसो महाबाहो कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो कूटजत्रूररिन्तमः आजानुबाहु सुशीरा सुललाड सुविक्रमः समसम विपक्तांग स्निग्धवर्ण प्रतापवान् बीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञ सत्यसन्तस्य प्रजानं सहिते रथः यशस्वी ज्ञानसम्पन्न शुचिर्वस्य समाधिमान् प्रजापति सम श्रीमान् तादारि पुनुषुधनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य स रक्षिता वेद वेदांग तत्त्वज्ञो धनुर्वेदे स निष्ठितः सर्वशास्त्रार्थ सद्वज्ञो स्मृतिमां प्रतिभानवान् सर्वलोकप्रिय सातुरदीनात्मा विचक्षणः सर्वथा पिगद सत्पि समुद्र इव सिन्धुभिः आर्य सर्वसमस्यैव सदैव प्रियदर्शनः सस सर्वगुणोपेद कौसल्यानन्द वर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिवाः विष्णुना चतुर्सो वीर्ये सोमवत्प्रिय दर्शनः कालाग्नि चतुर्सक्रोते क्षमया पृथिवी समः धनदेन समस्यात्के सत्ये धर्म इवापरः दमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं
प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौ राज्येन संयोक्तुमैच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्पारान् दृष्ट्वा भार्यादकैकयी पूर्वं तत्तवरा देवी परमेन मया च विवासनं स रामस्य परदस्याभिषेचनम् स सत्यवचनात् राजा धर्मभासेन संयतः विवास यामास सुदं रामं दशरथप्रियम् स जगाम वनं वीरप्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो प्रादा लक्ष्मणोऽनुज कामः स्नेहात् विनयसम्पन्न सुमित्रानन्दवर्धनः प्रातरं दयुतो प्रादुसुप्रात्र मनो दर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुकदा रामं ससिनं रोहिणी यथा भौरैरनुकतो दूरं पित्रा दशरथेन सा शृङ्गिभेरपुरे सुदं गङ्गाकूले व्यसर्जयत् गुगमासाद्य धर्मात्मा निषादातिपदिं प्रियम् गुहेन सहितो रामलक्ष्मणेन स सीतया ते वनेन वनं गत्वा नदीस्तीर्त्वा बहुधा चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमा वसदं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्गासास्तत्र तेन्यवसन् सुखं चित्रकूटं कते रामे पुत्रशोका दुरस्तथा राजा दशरथ स्वर्गं जगाम विलपन् सुदं मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्विजैः नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः स जगाम वनं वीरो रामपादप्रसादः कत्वादु स महात्मानं रामं सत्यपराक्रमम् अयाचत् प्रातरं रामम् आर्यभाव पुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि भरमोतार सुमुखः सुमहायसा नैच्छैत् पितुरादेशात् राज्यं रामो महाबलः पादुके शास्य राज्याय न्यासं तत्त्वा पुनः पुनः निवर्धयामास ततो भरतं भरताग्रजः स काममनवाप्यैव रामपादावो बभ्रुसन् नन्दिग्रामे करोत् राज्यं रामागमनकाङ्क्षया कथेदु भरते श्रीमान् सत्यसन्तो जितेन्द्रियः रामस्तु पुनरालक्षय नागरस्य जनस्य स
तत्रागमनमेकाग्रो दण्डकान् प्रवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विरादं राक्षसं हत्वा सरभङ्गं तदर्शगः सुदीक्ष्णं साप्यगीस्त्यं स अगस्त्यभ्रातरं तदा अगस्त्यवचनाच्चैव जग्रावाह्यन्त्रं शरासनं कडगं स परम प्रतिस्तूणि साक्षय सायकौ वसतस्तस्य रामस्य वने वनचरै सह ऋषोऽप्याह मन्सर्वे वदाय सुररक्षसां सदेशां प्रतिशुस्राव राक्षसानां तदावने प्रतिज्ञातः स रामेण वद संयति रक्षसाम् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी तदशूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् करं तिरिशिरसं सैव दूषणं सैव राक्षसं निजगानरणे रामस्तेषां सैव भतानुकान् वने तस्मिन्निवसदा जनस्थाननिवासिनां रक्षसां निगदान् यासन् सहस्राणि चतुर्दश तदो ज्ञातिपदं श्रुत्वा रावणक्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमान सुबहुसो मारीचेन स रावणः न विरातो बलवता क्षमो रावणतेन ते अनातृद्यतो तद्वाक्यं रावणकालसोदितः जगाम सह मारीस तस्याश्रमपदं तदा तेन माया विना दूरमभवाह्य निरुपात्मजौ जकार भार्यां रामस्य कृतत्रं हत्वा जडायुषं कृद्रं स निहतं दृष्ट्वा हृतां श्रुत्वा स मैथिलीं राघवशोकसन्तप्तो विललाबाकुलेन्द्रियः ततस्तेनैव शोकेन कृत्रं तगत्वा जडायुषं मार्गमाणो वने सीतां राक्षसं सन्त दर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहु तथाग स्वर्गदर्श सः ससास्य कथयामास सबरीं धर्मचारिणीं श्रमणीं धर्मणि पुनामभि गच्छेति राघवं सोऽभ्यगच्छन्मगातीत सबरीं शत्रुसुदनः सबर्या भूषित सम्यक् रामो दशरथात्मजः पम्बातीरे हनुमता लङ्केतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय स तत्सर्वं संसत् रामो महाबलः आदितस्तत् यदा वृतं सीतयासविशेषदः सुग्रीवः सापि तत्सर्वं श्रुत्वा रामस्य वानरः सखारसज्ञं रामेण प्रीतस्सैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकदनं प्रति
रामायावेति तं सर्वं प्रणयातु कितेन स प्रतिज्ञातं स रामेण तदा वालिवदं प्रति वाल्सीनस्य बलं तत्र कदा यामास वानरः सुग्रीवसङ्गिरसासि नित्यं वीर्येण राघवे राघव प्रत्ययार्धं तुतुन्तुबे कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबागो प्रेक्ष्य शास्ति महाबलः पादाङ्कुष्ठेन शिक्षेव सम्पूर्णं दशयोजनं पिबेद सबुन सालान् सप्तैकेन मगेषुना किरिं रसादलं सैव जनयन् प्रत्ययं तदा तदप्रीतिमनास्तेन विश्वस्तस महाकविः किष्किन्तां रामसहितो जगामस गुहां तथा तदो गर्जत्तरिवर सुग्रीवो हेमपिङ्गळः तेन नातेन महता निर्जगाम हरीश्वरः अनुमान्यत्तथा तारां सुग्रीवेण समागतः निजगानस तत्रैनं सरेणैकेण राघवः तद सुग्रीववचना तत्त्वा वालेन माहवे सुग्रीवमेव तद्राज्ये राघव प्रत्यपादयत् स सर्वान् समानीय वानरान् वानरर्षभः दिशप्रदस्तापयामास दिदृक्षुर्जनकात्मजम् तदो कृत्रस्य वसनात् सम्पोधिर्हनुमान् बलि शतयोजन विस्तीर्णं बुभ्लुवे लवणार्वणं तत्र लङ्कां समासाद्य पुरीं रावणबालितां तदर्श सीतां ध्यायन्तीम् अशोकवनिकां कदां निवेदयित्वा विज्ञानं प्रवृत्तिं स निवेद्य सा समाश्वास्य स वैदेहीं मर्दयामास पञ्चसेनाग्रहान् तत्त्वा सप्तमन्त्री सुतानभि सुरमक्षं स निष्पिष्य ग्रहणं समुभागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा भयिता महात्वरात् मर्षयन् राक्षसान् वीरो यन्त्रेण स्तान् यदृच्छया तदो त्यक्त्वा पुरीं लङ्कां ऋते सीतां समैथिलीं रामाय प्रियमाख्यातुं पुनः रायान् महाकविः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं नयवेदय तमेयात्मा दृष्टा सीतेति तत्त्वदः तद सुग्रीव सहितो गत्वा धीरं महोदधि समुद्रं शोमयामास शरैरादित्यसन्निभै दर्शयामास सात्मानं समुद्रसरितां पदिः समुद्रवसनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामसीतामनुप्राप्य परां व्रीडामुपागमत् तामुवास ततो राम परुषं जनसंसति आमृक्ष्यमाना सा सीता विवेश ज्वलनं सती तदोऽग्निवसनात् सीतां ज्ञात्वा विगतकल्मषाम् बभौ राम सम्पृष्टभूषित सर्वदैः
कर्मणा तेन महदा त्रैलोक्यं ससरासरम् स देवर्षिगणं दुष्टं राघवस्य महात्मनः अभिशिष्य स लङ्कायं राक्षसेन्द्रं विभीषणं कृतत्यस्तथा रामो विज्वर प्रमुमोतः देवताभ्यो वरं प्राप्य समुत्थाप्य स वानरान् अयोध्यां प्रस्थितो रामपुष्पकेण सुकृद्वृतः भरद्वाजाश्रमं गत्वा रामसत्यपराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् पुनराज्ञायिकां जल्पन्तु सुग्रीव सहितस्तः सह पुष्पकं तस्थ मारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जडां हित्वा भ्रातृभिः सहितो नः रामसीतामनुप्राप्य राज्यं पुनरवाप्तवान् भृगरुष्टमुदितो लोकस्तुष्टपुष्ट सुधार्मिकः निरामयो हयरोगस्य दुर्भिक्ष भयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषा क्वचित् नार्यः सा विधवा नित्यं भविष्यन्ति पतिव्रता न सानित्यजं भयं किञ्चिन्नाप्सु मञ्चन्ति जन्तवः न वादजं भयं किञ्चिन्नाभि जवकृतं तदा न साभिक्षद्भयं तत्र न तस्करभयं तदा न कराणि सराक्षाणि धनधान्ययुधानि सा नित्यं प्रमुदिता सर्वे यदा कृतयुगे तदा अश्वमेध सतैरिष्ट्वा तदा बहुसुवर्णकै कवां गोट्ययुधं तत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायसा राजवंशान् सदगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं स लोकेऽस्मिन् स्वे स्वे धर्मे नियोष्यति दशवर्षसहस्राणि दशवर्षधानि स रामो राज्यमुपाचित्वा ब्रह्मलोकं गमिष्यति इतं पवित्रं पावनं पुण्यवेदैः संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रसगणप्रीत्य स्वर्गे महीयते पठन् द्विजो वा कृशपद्ममीयात् स्यायात् रक्षित्रियो भूमिपतित्वमीयात् वणिज्जन पण्यबलत्वमीयात् जनस शूद्रोऽभिमगत्तत्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे नारदवाक्यं नाम प्रथमः सर्गः।